यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयज्ञस्यामपतयोरयीनाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेन शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरीज्ञये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यंशः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानेरध्येति ऋषिभिः संभृतगम् रसम् सर्वगम् सपूतमश्नाति स्वदितम् मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगम् रसम् तस्मै सरस्वती दुहे क्षीरगम् सर्पिर्मधूदकम् पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगम् हितम् पावमानेर्दिशन्तु नः इमम् लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावानी स्वस्त्ययनीः सुदुघा हि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगम् हितम् येन देवाः पवित्रेण आत्मानम् वणदे सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यम् पवित्रम् शतोद्यामगम् हिरण्मयम् तेन ब्रह्मविदो वयम् पूतम् ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमः स्वस्त्या वरुणः समीक्ष्य यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छय्योरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः शन्नो अस्तु द्विपदे शञ्चत्पदे ॐ शान्तिः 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 गोपादये स्वाहा भुवनपतये स्वाहा भूतानां पतये स्वाहा गन्धर्वत्वा विश्वावसपरे दधातु विश्वस्यारिष्ये यजमानस्य परिधिरस्यग्निर्लेलितः इन्द्रस्य बाहुरसि दक्षिणो विश्वस्यारिष्ये यजमानस्य परिधिरस्यग्निर्लेलितः मित्रावरुणोत्तरतः परे धत्तां ध्रुवेण धर्माणा विश्वस्यारिष्ये यजमानस्य परिधिरस्यग्निर्लेलितः समेधेमहे अग्ने बृहन्तामध्वरे समिदासि सूर्यस्त्वा पुरस्तात्पादुकस्यास्ते नभिसस्ते सवितुर्बाहोस्थाः ऊर्णं मृदसं त्वा तृणामि श्वासस्थं देवेभ्यः त्वा वसावो रुद्रा आदित्याः सदन्तो घृताच्चासि जोर्नामसेदं प्रियेण धाम्ना प्रिय सदासि सेद
घटाच्चस्योपभ्रन्नामसेदं प्रियनधाम्ना प्रिय सदा ससेदा घटाच्चस्ध्रुवानामसेदं प्रियनधाम्ना प्रिय सदा ससेद प्रियनधाम्ना प्रिय सदा ससेदा ध्रुवा सदन्त्रतस्य यो नदा विष्णो पाहि पाहि यज्ञं पाहि यज्ञपादिं पाहि मां यद्यन्यम् अग्नेः वाजजित्वाजं त्वा सरिष्यन्तं वाजजितज्ञसम्मार्जुने नमो देवेभ्यः स्वधा पितृभ्यः स्वयमे मे भूयास्तम् अस्कन्नमद्याज्यं देवेभ्यः सम्प्रेयसम् अग्रेण विष्णो मा त्वावक्रमिषम् वसोमते मग्नेत छायामुपस्थेषं विष्णोस्थानामसे यदा इन्द्रो वीर्यमकर्णोदोर्ध्वरास्थात् अग्नेर्होत्रं वेद्योत्यम् अवादां वाद्या वा पृथिवे अवत्वं या वा पृथिवे स्वेष्टकृद्देवेभ्य इन्द्र आज्येन हविषा भूत् स्वाहा संज्योतिषा ज्योतिः अत्र पितरो मादयध्वं यथा भागमावृषायध्वम् अमे मदन्त पितरो यथा भागमावृषायिषता उपाहोता पृथिवे मातोपमां पृथिवे माता ह्वायताम् अग्निराग्नेद्रात् स्वाहा उपाहोतोद्योष्पितोपमां द्योष्पिता ह्वायताम् अग्निराग्नेद्रात् स्वाहा मयेदमिन्द्रायन्द्रियं ददात् त्वस्मान् भ्रायो मघवानस्य जन्ताम् अस्माकग्गासं त्वाशिषः सत्यानः सन्त्वाशिषाः अग्नेः वाजयद्वाजं त्वा सस्रवाग्सं वाजयतग्सम्मार्जुमे देवासवितरेदं त्वावृणते बृहस्पतिं ब्रह्माणम् तदहं मनसा प्रब्रवीमि मनो गायत्र्यै गायत्रे द्रष्टभे द्रष्टव्यगत्यै जगत्यनुष्टभे अनुष्टप्रजापातय प्रजापातर्विश्वेभ्यो देवेभ्यः बृहस्पतिर्देवानां ब्रह्माहं मनुष्याणां भूर्भुवः स्वर्निरस्तः पाप्मेदमहं बृहस्पते सदसि दामे नेत्रस्य त्वा चक्षुषा प्रदेक्षे देवस्य त्वा सवितः प्रसवेश्विना बाहुभ्यां पूर्णहस्ताभ्याम् प्रतिगृह्णामि पृथिव्यास्त्वानाभो साधयाम्यदित्या उपस्थे देवस्य त्वा सवितः प्रसवेश्विनोर्बाहुभ्यां वोष्णाहस्ताभ्याम् आददेग्नेष्वास्येन प्राश्नामि बृहस्पतिर्मुखेन या अप्सुन्दर्देवतास्था इदग्नशमयन्तो स्वाहा कृतं जठरमिन्द्रस्य गच्छ
घसिना मे मा सम्पृक्ता ऊर्ध्वं मे नाभ्यस्येदा इन्द्रस्य त्वा जठरे साधयामि प्रजापातिर्भागोऽस्योर्जस्वान् पयस्वान् प्राणापानो मे पाहि समानो व्यानो मे पाशुदानो व्यानो मे पाहि ऊर्ध्वस्योर्जमये धेक्यक्षेतिरसि मामे क्षेष्ठा अमुत्रामुष्मिन् लोकैः च येषा ते अग्ने समेत्तया वर्धस्व चाचप्यायस्व वर्धिषेमहे च वयमाचप्यासिषेमहे एतत्ते देवसवितर्यज्ञं प्राहुर्बृहस्पतये ब्रह्मणे तेन यज्ञमवतेन यज्ञपातिं माम वा मनो ज्योतिर्जुषधामाज्यस्य बृहस्पतिर्यज्ञमिमन्तानोत् अरेष्टं यज्ञज्ञसमिमं दधातु विश्वे देवास इहमादयन्तामो प्रतिष्ठा अग्ने सोमयोरुज्येति मनोर्येषं वाजस्य मा प्रसवेन प्रोहामे अग्ने सोमो तमपानुदतायोऽस्मान् वेष्टियञ्च वयं विष्मो वाजस्येनं प्रसवेनापोहामे इन्द्राग्न्योरुज्येति मनोर्येषं वाजस्य मा प्रसवेन प्रोहामे इन्द्राग्ने तमपानुदतायोऽस्मान् वेष्टियञ्च वयं विष्मो वाजस्येनं प्रसवेनापोहामे वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वा सञ्जानादान्या वा पृथिवे मित्रावरुणो त्वा वृष्ट्यावदाम् यन्तो वयोरिप्तोरिहानामरुतां प्रसादें गच्छा वासा पृष्ठर्भो त्वा दिवं गच्छ ततो नो वृष्टिमावाह चक्षुष्पासि चक्षुर्मे पाहि यं पारधिं पर्यदत्था अग्ने देव पणिभिर्गुह्यमानः तन्तायेतमनुजोषं भराम्येषणे त्वदाप चेतयातये अग्ने प्रियं पाथोपेतं सज्ञश्रवभागास्थेष बृहन्तः प्रस्तरेष्ठाः पारिदयश्च देवाः इमां वाचमभिविश्वे गृणन्त आसद्यास्मिन् बर्हिषे मादयध्वग्स्वाहा पाट् घृता चेस्तोधुर्योपातज्ञ सोम्ने स्थ सोम्ने मा धत्तम् दब्दायोषेतमपाहिमादित्यो पाहि प्रसत्ये पाहि दुरेष्टे पाहि दोरत्मन्ये अविषन्नप्यतं कृणु सुषदायो नो स्वाहा वाट् अग्नये सम्भे सपातये स्वाहा सरस्वत्यै यशो भगिन्यै स्वाहा ओघाले मुषाले यच्चोर्पासिश्लेषदिषदि यत्कपाले उत्पृशो विपृषः सञ्जोमि सत्याः सन्त यजमानस्य कामा स्वाहा
आप्यायतां ध्रुवा हविषा घृतेन यज्ञं यज्ञं प्रते देवयद्भ्यः सूर्याय ऊर्ध्वो आदित्या उपस्थ ऊर्ध्वारा पृथिवी यज्ञ अस्मिन् देवा गातुविदो गातुमित्वा गातुमेताम् मनसस्पत इमं देव यज्ञ स्वाहा वादेधाः संबर्हिरं हविषा घृतेन समादित्यैरसोभिः सम्मरुद्भिः समिन्द्रो विश्वदेवेभिरङ्गां दिव्यन्नभो गच्छतु यत्स्वाहा तस्त्वा विमुञ्जति सत्त्वा विमुञ्जति कस्मै त्वा विमुञ्जति तस्मै त्वा विमुञ्जति कोशाय रक्षसां भागोऽसि वेषोऽस्य पवेषोत्वेषतो ग्रीवा उपवेविड्ढि वेषो अग्ने सुभगधारयेह वृद्धाः कार्पण्या अनापाहिनो यथासं विहोमे त्वा सुभगसो भगाय पुरोतमं पुरोतस्र अस्त्यन् संवत्स्य सापयसा सन्तनोभिरगं महिमनसा सग्शिवेन त्वष्टा सुदत्रो विदधातुरायो नो मार्ष्ट तन्वो यद्विलिष्टम् यज्ञसञ्चातवाचा शिवे मे सन्तिष्ठस्वारिष्ट मे सन्तिष्ठस्वस्विष्ट मे सन्तिष्ठस्व दिवि विष्णुर्व्यग्रस्तजागतेन छन्दसा ततो निर्मग्धः योऽस्मान् वेष्टयं च वयं विष्मः अन्तरिक्षे विष्णुर्व्यग्रस्तत्रेष्टोभेन छन्दसा ततो निर्भक्तः योऽस्मान् वेष्टयं च वयं विष्मः पृथिव्यां विष्णुर्व्यग्रस्तगायत्रेण छन्दसा ततो निर्भक्तः योऽस्मान् वेष्टयं च वयं विष्मः अस्मादन्नादस्य प्रातिष्ठाया अगन्न स्वाहा संज्योतिषा भूमा स्वयं भोरासि श्रेष्ठोदा वर्चो मे देहि सूर्यस्यावृतमन्भावर्ते अग्नेः गृहपते सुगृहपतिरहं त्वया गृहपत्या भूयासं सुगृहपतिस्त्वं मया गृहपत्या भूयाः अस्थोरिणो गार्हपत्यानि सन्तु शतज्ञहिमाः तिग्मेन नस्तेजसा सज्ञसे साध्ये सूर्यस्य वृतमन्भावर्ते उर्विष्णो विक्रमस्वरुक्षयायणस्कृधि घृतं घृतयोनेऽपि भप्रप्रयज्ञपातिन्त्यराम् ततो सन्तोरस्य नो मातनुहे अस्मिन् यज्ञस्याग्रसाधुकृत्यायामस्मिन् लोके इदं मे कर्मेदं वीर्यं पुत्रोऽनुसन्तानोत अग्नेः व्रतपदे व्रतमाचारिषं तदशकन्तन्मे राधे इदमहय्य एवास्मि स एवास्मि
अग्नये गव्यवाहनाय स्वाहा सोमाय विद्महे स्वाहा अपाहता असुरा रक्षाग्रसिवे दिशदाः ये रूपाणि प्रतिमुञ्चमाना असुराः सन्तः स्वधया चरन्ति परापुरो निपुरो भन्त्यग्निष्टां लोकात् प्रणोदात्यस्मात् अत्रापितरो मादयध्वं यथा भागमावृषायध्वम् अमे मदन्तपितरो यथा भागमावृषा इषतः नमो वः पितरः सुष्माय नमो वः पितरस्तपसे नमो वः पितरो यज्जीवन्तस्मै नमो वः पितरो रसाय नमो वः पितरो घोराय मन्यवे स्वधाये वः पितरो नमः एतद्वः पितरो वासो गृहान्नः पितरो दत्ता उदायोषास्त्वायुषोत्पर्जन्यस्य धामभिः उदस्थाममृता अणो आदत्त पितरो गर्भं कुमारं पुष्करस्रजं यथेह पुरुषो सत् ऊर्जं वहं वेरमृतं घृतं पयः केलालं परिश्रुतं स्वधास्था तर्पयत मे पितॄन् अध्वर्युम् अभ्याह्वयत इत्यभिआह्वयते वज्रम् एनम् अभिप्रेति वर्तयति उक्थशा इत्युक्थशाः इति आह प्रातः सवनमिति प्रातः सवनम् प्रतिकीर्त्येति प्रतीकीर्त्या त्रीणि एतानि अक्षराणि त्रिपदेति त्रिपदाः गायत्री गायत्रम् प्रातः सवनमिति प्रातः सवनम् गायत्र्या एव प्रातः सवन इति प्रातः सवने वज्रम् अन्तः धत्ते उक्थम् वाचि इति आहापाध्यन्दिनम् सवनम् प्रतिकीर्त्येति प्रतिकीर्त्या चत्वारि एतानि अक्षराणि चतुष्पदेति चतुः पदाः त्रिष्टुभम् माध्यन्दिनम् सवनम् त्रिष्टुभा एव माध्यन्दिने सवने वज्रम् अन्तः धत्ते उक्थम् वाचि इन्द्राय इति आह तृतीयसवनमिति तृतीयसवनम् प्रतिकीर्त्येति प्रतिकीर्त्या सप्त एतानि अक्षराणि सप्तपदेति सप्तपदा शक्वरी शाक्वरा शाक्वरा वज्रः वज्रेण एव तृतीयसवन इति तृतीयसवने वज्रम् अन्तः धत्ते ब्रह्मवादिन इति ब्रह्मवादिनः पदन्तु वै अध्वर्युः स्यात् यः यथा सवनमिति यथा सवनम् प्रतिकर इति प्रतिकरे छन्दागंसि सम्पादयेदिति सम्पादयेत् तेजः प्रातः सवन इति प्रातः सवने आत्मन् दधीता इन्द्रियम् माध्यन्दिने सवने पशून् तृतीयसवन इति तृतीयसवने इति उक्थशा इत्युक्थशाः इति आह प्रातः सवनमिति प्रातः सवनम् प्रतिकीर्त्येति प्रतिकीर्त्या त्रीणि एतानि अक्षराणि त्रिपदेति त्रिपदा गायत्री गायत्रम् प्रातः सवनमिति प्रातः सवनम् प्रातः सवन इति प्रातः सवने एव प्रतिगर इति प्रतिगरे छन्दागंसि समिति पादयति अथो इति तेजः वै गायत्री तेजः प्रातः सवनमिति प्रातः सवनम् तेजः एव प्रातः सवन इति प्रातः सवने आत्मन् धत्ते उक्थम् वाचि इति आहापाध्यन्दिनम् सवनम् प्रतिकीर्येति प्रतिकीर्य चत्वारि एतानि अक्षराणि
चतुष्पदेति चतुः पदा त्रिष्टुप त्रैष्टुभम् माध्यन्दिनं सवनं माध्यन्दिने एव सवने प्रतिगर इति प्रतिगरे छन्दागुंसे समिति पादयति अथो इति इन्द्रियं वै त्रिष्टुक इन्द्रियं माध्यन्दिनं सवनम् इन्द्रियम् एव माध्यन्दिने सवने आत्मन् धत्ते उक्तं वाचि इन्द्राय इति आह तृतीय सवनमिति तृतीय सवनं प्रतिगीर्येति प्रतिगीर्य सप्त एतानि अक्षराणि सप्तपदेति सप्तपदा शक्वरी शाक्वराः पशवः जागतम् तृतीय सवनमिति तृतीय सवनं तृतीय सवन इति तृतीय सवने एव प्रतिगर इति प्रतिगरे छन्दागंसे समिति पादयति अथो इति पशवः वै जगति पशवः तृतीय सवनमिति तृतीय सवनं पशून् एव तृतीय सवन इति तृतीय सवने आत्मन् धत्ते यत् वै होता अध्वर्युम् अभ्याह्वयत इत्यभि आह्वयते आव्यम् अस्मिन् दधाति तत् यत् न अपहनीतेत्यपहनीता पुरा अस्य संवत्सरादिति संवत्सरात् गृहे एति वेवीरन् शोगुंस आमोदः इव इति प्रत्याह्वयत इति प्रति आह्वयते तेन एव तत् अपेति हते यथा वै आयतामित्यायतां प्रतीक्षत इति प्रतीक्षते एवम् अध्वर्युः प्रतिगरमिति प्रतिगरं प्रतीति ईक्षते यत् अभिप्रतिगृणीयादित्यभि प्रतिगृणीयात् यथा आयतयेत्यायतया समृच्छत इति समृच्छते तादृक् एव तत् यत् अर्धर्चादित्यर्धर्चात् लुप्येत यथा धावद्भ्य इति धावद्भ्यः हीयते तादृक् एव तत् प्रबाहुगिति प्रबाहुक् वै ऋत्विजाम् उद्गीथा इत्युत गीथाः उद्गीथ इत्युत गीथः एव उद्गातृणामित्युत गातृणाम् ऋचः प्रणव इति प्रणवः उक्थशगंसिनामित्युक्थशगंसिनाम् प्रतिगर इति प्रतिगरः अध्वर्यूणाम् यः एवं विद्वान् प्रतिगृणातीति प्रतिगृणाति अन्नात इत्यन्न अतः एव भवति एति अस्या प्रजायामिति प्रजायाम् वाजी जायते इयं वै होता असौ अध्वर्युः यत् आसीनः शगंसति अस्याः एव तत् होता न एति आस्ते इव हि इयम् अथो इति इमाम् एव तेन यजमानः दुहे यत् तिष्ठन् प्रतिगृणातीति प्रतिगृणाति अमुष्याः एव तत् अध्वर्युः न एति तिष्ठति इव हि असौ अथो इति अमुम् एव तेन यजमानः दुहे यत् आसीनः शगंसति तस्मात् इतः प्रदानमितीतः प्रदानं देवाः उपेति जीवन्ति यत् तिष्ठन् प्रतिगृणातीति प्रतिगृणाति तस्मात् अमुतः प्रदानमित्यमुतः प्रदानं मनुष्याः उपेति जीवन्ति यत् प्राङ् आसीनः शगंसति प्रत्यङ् तिष्ठन् प्रतिगृणातीति प्रतिगृणाति तस्मात् प्राचीनं प्रेतः धीयते प्रतीचीः प्रजा इति प्रजाः जायन्ते यत् वै होता अध्वर्युम् अभ्याह्वयत इत्यभि आह्वयते वज्रम् एनम् अभिप्रेति वर्तयति पराङ् एति वर्तते वज्रम् एव तत् करोति उपयाम गृहीत इत्युपयाम गृहीतः असि वाक्षसदिति वाक्षासत् असि वाक्पाभ्यामिति वाक्पाभ्यां त्वा क्रतुपाभ्यामिति क्रतुपाभ्याम् अस्य यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्याम् गृह्णामि उपयाम गृहीत इत्युपयाम गृहीतः असि ऋतसदित्यर्तसत् असि चक्षुष्पाभ्यामिति चक्षुः पाभ्यां त्वा
कर्तुपाभ्यामिति क्रतुपाभ्याम् अस्या यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्याम् गृह्णामि उपयाम गृहीत इत्युपयाम गृहीतः असि श्रुतसदिति श्रुतसत् असि श्रोत्रपाभ्यामिति श्रोत्रपाभ्याम् त्वात् कर्तुपाभ्यामिति क्रतुपाभ्याम् अस्या यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्याम् गृह्णामि देवेभ्यः त्वात् विश्वदेवेभ्य इति विश्वदेवेभ्यः त्वात् विश्वेभ्यः त्वात् देवेभ्यः विष्णो उरुक्रमेत्युरुक्रम एषः ते योनिः तं रक्षत्व तं रक्षस्व एषः ते सोमः तं रक्षस्व तं ते दुश्चक्षा इति दुः चक्षाः मा अवेतीख्यत् मयि वसुः पुरो वसुरिति पुरः वसुः वाक्पा इति वाक्पाः वाचं मे पाहि मयि वसुः विदद्वसुरिति विदत् वसुः चक्षुष्पा इति चक्षुः पाः चक्षुः मे पाहि मयि वसुः संयद्वसुरिति संयत् वसुः श्रोत्रपा इति श्रोत्रपाः श्रोत्रं मे पाहि भूः असि श्रेष्ठः रश्मीनां प्राणपा इति प्राणापाः प्राणमिति प्राणं मे पाहि धूः असि श्रेष्ठः रश्मीनाम् अपानपा इत्यपानपाः अपानमित्यपानं मे पाहि यः नः इन्द्रवायु इति इन्द्रवायु मित्रावरुणाविति मित्रावरुणौ अश्विनौ अभिदासतीत्यभिदासते भ्रातृव्यः उत्पिपीत इत्युत्पिपीते शुभः पति इति इदम् अहं तं धरं पादयामि यथा इन्द्र अहम् उत्तम इत्युत्तमः चेतयानि प्रेति सह अग्ने तव ऊतिभिरित्यूतिभिः सुवीराभिरिति सुवीराभिः तरति वाजकर्मभिरिति वाजकर्माभिः यस्य त्वं सख्यम् आविथा प्रेति होत्रे पूर्व्यं वचः अग्नये भरत बृहत् पिपामिति विपां ज्योतिगंषि बिभ्रते न वेधसे अग्ने त्रीते वाजिना त्रिसधस्थेति सधस्था तिस्रः ते जिह्वाः ऋतजातेत्यर्तजाता पूर्वीः तिस्रः ऊते तनुवः देववाता इति देववाताः ताभिः नः पाहि गिरः अप्रयुच्छन्नित्यप्रयुच्छन् समिति वां कर्मणा समिति ईशा हिनोमि इन्द्र विष्णु इति इन्द्र विष्णु अपसः पारे अस्य जुषेथां यज्ञं द्रविणं च भक्तम् अरिष्टैः नः पथिभिरिति पथिभिः पारयन्ता उभा जिज्ञथुः न परेति जयेथे इति न परेति जिज्ञे एकतरः छना एनोः इन्द्रः च विष्णु इति यत् अपस्पृधेथां त्रेधा सहस्रं वीति तत् ऐरयेथां त्रीणि आयुगुंषि तव जातवेद इति जाता वेदः तिस्रः आजानीरित्याजानीः उषसः ते अग्ने ताभिः देवानाम् अवह यक्षि विद्वान् अथ भव यजमानाय शं योः अग्निः त्रीणि त्रिधातूनि त्रिधातूनि एति क्षेति विदथा कविः सः त्रीन् एकादशान् इह रक्षत् च विप्रयत् च नः विप्रः एति क्षेति विदथा कविः सः त्रीन् एकादशान् इह यक्षत् च विप्रयत् च नः विप्रः दूतः परिष्कृतः नभन्ताम् अन्यके समे इन्द्र विष्णु इति इन्द्र विष्णु दृगंहिताः शम्बरस्य नवापुरः नवतिं च स्न्यथिष्टम् शतं वर्चिनः सहस्रं च साकं हथः अप्रति असुरस्य वीरान् उत माता महिषम् अन्विति अवेनत्
अमी इति त्वा आजहति पुत्रा देवाः अथ अब्रवीत् वृत्रम् इन्द्रः हनिष्यन् सखे विष्णो इति वितरमिति वीतरम् वीति क्रमस्व अग्ने तेजस्विन् तेजस्वी त्वम् देवेषु भूयाः तेजस्वन्तम् माम् आयुष्मन्तम् वर्चस्वन्तम् मनुष्येषु कुरु दीक्षायै च त्वा तपसः च तेजसे जुहोमि तेजो विदिति तेजः वित् असि तेजः मा हासीत् मा अहम् तेजः हासिषम् मा माम् तेजः हासीत् इन्द्र ओजस्विन् ओजस्वी त्वम् देवेषु भूयाः ओजस्वन्तम् माम् आयुष्मन्तम् वर्चस्वन्तम् मनुष्येषु कुरु ब्रह्मणः च त्वा क्षत्रस्य च ओजसे जुहोमि ओजो विदित्योजः वित् असि ओजः मा हासीत् मा अहम् ओजः हासिषम् मा माम् ओजः हासीत् सूर्य भ्राजस्विन् भ्राजस्वी त्वम् देवेषु भूयाः भ्राजस्वन्तम् माम् आयुष्मन्तम् वर्चस्वन्तम् मनुष्येषु कुरु वायोः च त्वा अपां च भ्राजसे जुहोमि सुवर्विदिति सुवः वित् असि सुवः मा हासीत् मा अहम् सुवः हासिषम् मा माम् सुवः हासीत् मयि मेधा मयि प्रजामिति प्राजाम् मयि अग्निः तेजः दधातु मयि मेधा मयि प्रजामिति प्राजाम् मयि इन्द्रः इन्द्रियम् दधातु मयि मेधा मयि प्रजामिति प्राजाम् मयि सूर्यः भ्राजः दधातु वायुः हिंकर्तेति हिं कर्ता अग्निः प्रस्तोतेति प्रस्तोता प्रजापतिरिति प्रजापतिः साम बृहस्पतिः उद्गातेत्युद्गाता विश्वे देवाः उपगातार इत्युपगातारः मरुतः प्रतिहर्तार इति प्रतिहर्तारः इन्द्रः निधनमिति निधनम् ते देवाः प्राणभृत इति प्राणभृतः प्राणमिति प्राणम् मयि दधतु एतत् वै सर्वम् अध्वर्युः उपाकुर्वन्नित्युपाकुर्वन् उद्गातृभ्य इत्युद्गातृभ्यः उपाकरोतीत्युपाकरोति ते देवाः प्राणभृत इति प्राणभृतः प्राणमिति प्राणम् मयि दधतु इति आह एतत् एव सर्वम् आत्मन् धत्ते इडा देवहूरिति देवहूः मनुः यज्ञनीरिति यज्ञानीः बृहस्पतिः उक्था मदानीत्युक्था मदानी शगंसिषत् विश्वे देवाः सूक्तवाच इति सूक्तवाचः पृथिवी मातः मा आहिगंसिः मधु मनिष्ये मधु जनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीमिति मधुमतीम् देवेभ्यः वाचम् उद्यासम् शुश्रूषेण्याम् मनुष्येभ्यः तम् मा देवाः अवन्तु शोभायै पितरः अन्विति मदन्तु वसवः त्वा प्रेति बृहन्तु गायत्रेण छन्दसा अग्नेः प्रियं पाथः उपेति इहि रुद्राः त्वा प्रेति बृहन्तु त्रैष्टुभेन छन्दसा इन्द्रस्य प्रियं पाथः उपेति इहि आदित्याः त्वा प्रेति बृहन्तु जागतेन छन्दसा विश्वेषां देवानां प्रियं पाथः उपेति इहि मान्दासूते शुक्रम् एति धूनोमि बन्धनासु कोतनासु नूतनासु रेषीषु मेषीषु वाशीषु विश्वभृत्स्विति विश्वभृत्सु माध्वीषु ककुहासु शक्वरीषु शुक्रासु ते शुक्रम् एति धूनोमि शुक्रम् ते शुक्रेण गृह्णामि अह्नः रूपेण सूर्यस्य रश्मिभिरिति रश्मिभिः एति अस्मिन् उग्राः अचुच्यवुः
दिवः धाराः असश्चतात् ककुहं रूपं वृषभस्य रोचते बृहत् सोमः सोमस्य पुरोगा इति पुरः गाः शुक्रः शुक्रस्य पुरोगा इति पुरः गाः यत् ते सोमा अदाभ्यं नाम जागृवे तस्मै ते सोमा सोमाय स्वाहा उशिके त्वं देवा सोमा गायत्रेण छन्दसा अग्नेः प्रियं पाथः अपीति इहि वशी त्वं देवा सोमा त्रैष्टुभेन छन्दसा इन्द्रस्य प्रियं पाथः उपेति इहि अस्मत्सखेत्यस्मत् सखा त्वं देवा सोमा जागतेन छन्दसा विश्वेषां देवानां प्रियं पाथः अपीति इहि एति नः प्राण इति प्राणः एतो परावत इति परावतः एति अन्तरिक्षात् दिवः परि आयुः पृथिव्याः अधीति अमृतम् असि प्राणायेति प्राणाय त्वा इन्द्राग्नि इति इन्द्र अग्नि मे वर्चः कृणुतां वर्चः सोमः बृहस्पतिः वर्चः मे विश्वे देवाः वर्चः मे धत्तम् अश्विना दधन्वे वा यत् इम् अन्विति वोचत् ब्रह्माणि वेः उ तत् परीति विश्वानि काव्या नेमिः चक्रम् इव अभवत् एतत् वै अपां नामधेयमिति नामधेयं गुह्यं यत् आधावा इत्याधावाः मान्दासु ते शुक्र शुक्रम् एति धूनोमि इति आह अपाम् एव नामधेयेनेति नामधेयेन गुह्येन दिवः वृष्टिम् अवेति रुन्धे शुक्रम् ते शुक्रेण गृह्णामि इति आह एतत् वै अह्नः रूपम् यत् रात्रिः सूर्यस्य रश्मयः वृष्ट्या आह ईशते अह्नः एव रूपेण सूर्यस्य रश्मिभिरिति रश्मिभिः दिवः वृष्टिं च्यावयति एति अस्मिन् उग्राः अचुच्यवुः इति आह यथा यजुरिति यथा यजुः एव एतत् ककुहं रूपं वृषभस्य रोचते बृहत् इति आह एतत् वै अस्य ककुहं रूपं यत् वृष्टिः रूपेण एव वृष्टिम् अवेति रुन्धे यत् ते सोमा अदाभ्यं नाम जागृवि इति आह एषः ह वै हविषा हविः यजति यः अदाभ्यं गृहीत्वा सोमाय जुहोति परेति वै एतस्य आयुः प्राण इति प्राणः एति संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभात् सम्भान् ज्योतिष्मादिस्तेजस्वानातपद्युस्तपन्नभि तपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిరే తేనెమో విరసము అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిరే
చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము చెలియ చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము కలయురతి కాంక్షలను కరుణారసము కలయు రతి కాంక్షలను కరుణారసము అలరుమై పులకలను అద్భుత రసం ಶ್ರೀ ಪದ್ಮಾವತಿಯೇ ನಮಃ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಹಾಗೂ ಮತ್ತಿತರ ಕಾರ್ಯಕ್ರಮಗಳನ್ನು ನೋಡಿದ್ದೀರಿ. ಇದೀಗ ಮಾಲಾ ಪರಿವರ್ತನೆ ಎನ್ನುವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಇದೀಗ ನಿರ್ವರ್ತಿಸುತ್ತಿರುವುದನ್ನು ಗಮನಿಸುತ್ತಿದ್ದೀರಿ. ಪರಮಾತ್ಮನಿಗೆ ಭಿನ್ನವಾಗಿ ಕಂಡಂತಹ ಜಗನ್ಮಾತೆ ಇದೀಗ ಪರಮಾತ್ಮನ ಜೊತೆಗೆ ವಿರಾಜಮಾನಳಾಗಿದ್ದಾಳೆ. ಶ್ರೀ ಶ್ರೀನಿವಾಸನು ಪದ್ಮಾವತಿ ದೇವಿಯ ಸಾಮೀಪ್ಯದಲ್ಲಿ ವಿರಾಜಮಾನನಾಗಿದ್ದಾನೆ. ಹೀಗೆ ಪರಮಾತ್ಮನ ಹಾಗೂ ಜಗಜ್ಜನನಿಯಾದ ಪದ್ಮಾವತಿ ದೇವಿಯರ ಇಬ್ಬರ ದರ್ಶನವು ಭಕ್ತರಿಗೆ ಶುಭಕರವಾದದ್ದು. ಇದೀಗ ಅಕ್ಷತಾರೋಪಣೆಯ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಿರ್ವಹಿಸುತ್ತಿರುವುದನ್ನು ತಾವು ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಈ ವಿಶೇಷವಾದಂತಹ ಕಾರ್ಯಕ್ರಮ ಸಮಸ್ತ ಭಕ್ತಜನರಿಗೆ ಮಂಗಳವನ್ನು ಉಂಟು ಮಾಡುವಂತಹ ಉದ್ದೇಶದಿಂದ ಕೂಡಿದ್ದಾಗಿದೆ. ಆದ್ದರಿಂದ ಇಂತಹ ಮಂಗಳಕರವಾದಂತಹ ದೃಶ್ಯವನ್ನು ವೀಕ್ಷಿಸುವ ಭಕ್ತರಿಗೆ ಅರಿಷ್ಟಗಳು ದೂರವಾಗಿ ಸಕಲ ಸಮೃದ್ಧಿಗಳೂ ಉಂಟಾಗುತ್ತವೆ. ಆದ್ದರಿಂದ ಆ ಜಗನ್ಮಾತೆಯ ದಿವ್ಯವಾದಂತಹ ಅನುಗ್ರಹವನ್ನು ಪಡೆದು ನಾವೆಲ್ಲರೂ ಕೃತಾರ್ಥರಾಗೋಣ. ಇಂದಿನ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಮಂಗಲಕರವಾದಂತಹ ಅನೇಕ ವಿಧಿವಿಧಾನಗಳನ್ನು ತಾವು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಇದೀಗ ಮಂಗಲ ನೀರಾಜನವನ್ನು ನಿವೇದಿಸಿ ಸಮಸ್ತ ಭಕ್ತಜನರಿಗೂ ಶುಭವನ್ನು ಹಾರೈಸಿದ್ದಾರೆ. ಆ ದಿವ್ಯವಾದಂತಹ ತೇಜಸ್ಸನ್ನು ಧಾರಣೆ ಮಾಡಿ ಎಲ್ಲ ವಿಧವಾದಂತಹ ಶುಭಗಳನ್ನು ಪಡೆದು ಕೃತಾರ್ಥರಾಗೋಣ. ಸರ್ವ ವಿಧವಾದಂತಹ ಶುಭಗಳನ್ನು ಒದಗಿಸುವಂತಹ ಆ ಜಗನ್ನಾಯಕನ ಜಗನ್ನಾಯಕಿಯ ದಿವ್ಯವಾದಂತಹ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಪೂರ್ಣತೆಯನ್ನು ಕಾಣುತ್ತಿದೆ. ವೇದ ಮಂತ್ರ ಪಠನ ಪುರಸ್ಸರವಾಗಿ ನಡೆಯುತ್ತಿರುವ ಈ ಮಂಗಳಕರವಾದಂತಹ ಕಾರ್ಯಕ್ರಮ ಭಕ್ತಜನರಿಗೆ ಉತ್ಸಾಹವನ್ನು ತುಂಬುತ್ತದೆ. ಈ ವಿಶೇಷವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ತಾವು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಸುಮುಹೂರ್ತೆ ಸಾವಧಾನ ಎನ್ನುವಂತೆ ಇದೀಗ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಪೂರ್ಣಾಹುತಿ ಮತ್ತಿತರ ಕಾರ್ಯಕ್ರಮಗಳು ನಡೆದು ಬರುತ್ತವೆ. ಆ ಮಂಗಳಕರವಾದಂತಹ ಒಂದು ದೃಶ್ಯಾವಳಿಯನ್ನು ತಾವು ಈ ಸಂದರ್ಭದಲ್ಲಿ ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಅಗ್ನಿಯಲ್ಲಿ ಲಾಜಹೋಮ ಎಂದು ನಡೆಯುವಂತಹ ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಿರ್ವರ್ತಿಸುತ್ತಾ ತಾವು ಗಮನಿಸಬಹುದು. ವಧುವರರು ಇಬ್ಬರೂ ಸೇರಿ ಮಾಡುವಂತಹ ಈ ಮಂಗಳಕರವಾದ ಕಾರ್ಯಕ್ರಮ ಇದಾಗಿದೆ. ಈ ಲಾಜಹೋಮ ಪ್ರಕ್ರಿಯೆ ಗೃಹಸ್ಥಾಶ್ರಮಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ಒಂದು ವಿಶೇಷವಾದಂತಹ ಹೋಮ. ಅರಳುಗಳಿಂದ ಆ ಅಗ್ನಿದೇವನನ್ನು ಪೂಜಿಸುವಂತಹ ಒಂದು ವಿಶೇಷವಾದ ಸಂದರ್ಭ ಇದಾಗಿದೆ. ಪರಮಾತ್ಮನ ಪರವಾಗಿ ಅರ್ಚಕರು ಈ ಆಹುತಿಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡುತ್ತಿದ್ದಾರೆ. ಭಕ್ತಜನರೆಲ್ಲರೂ ಕೂಡ ಆನಂದದಿಂದ
ಈ ವಿಶಿಷ್ಟವಾದಂಥ ಒಂದು ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸುತ್ತಿದ್ದಾರೆ. ಅಗ್ನಿಹೋತ್ರನು ಸಮಸ್ತ ಆಹುತಿಗಳನ್ನು ಸ್ವೀಕರಿಸಿ ಆಯಾ ದೇವತೆಗಳಿಗೆ ಸಮರ್ಪಿಸುತ್ತಾನೆ. ಇದೀಗ ವಿವಾಹದ ಪ್ರಧಾನ ಹೋಮದ ಪ್ರಕ್ರಿಯೆಗಳನ್ನು ಪೂರ್ಣಗೊಳಿಸಿ ಪೂರ್ಣಾಹುತಿ ಮತ್ತು ಇತರ ಪ್ರಕ್ರಿಯೆಗಳನ್ನು ನಿರ್ವಹಿಸುತ್ತಾರೆ. ಅಗ್ನಿ ಪ್ರತಿಷ್ಠಾಪನಾದಿ ಪ್ರಕ್ರಿಯೆಗಳೊಂದಿಗೆ ಪ್ರಾರಂಭವಾದ ಇಂದಿನ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ಶುಭಕರವಾಗಿ ಭಕ್ತಜನರಿಗೆ ಆನಂದವನ್ನು ಉಂಟು ಮಾಡುವಂತಹ ರೀತಿಯಲ್ಲಿ ನಡೆದು ಬಂದಿದ್ದನ್ನು ತಾವು ಗಮನಿಸಬಹುದು. ಇದೀಗ ಪೂರ್ಣಾಹುತಿಯ ಸಂದರ್ಭದಲ್ಲಿ ಅನೇಕ ವಿಧವಾದಂತಹ ದ್ರವ್ಯಗಳೊಂದಿಗೆ ಈ ಹೋಮ ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಿರ್ವಹಿಸುತ್ತಾರೆ. ಗೃಹಸ್ಥಾಶ್ರಮಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತೆ ಅನೇಕ ವಿಧಿವಿಧಾನಗಳನ್ನು ನಿರ್ವಹಿಸಬೇಕು ಎನ್ನುವಂತಹ ಮಾರ್ಗದರ್ಶನವಿದೆ. ಅದಕ್ಕನುಗುಣವಾದಂತಹ ರೀತಿಯಲ್ಲಿ ಈ ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಿರ್ವಹಿಸುತ್ತಿದ್ದಾರೆ. ಈ ಒಂದು ಸಂದರ್ಭದಲ್ಲಿ ಆಹುತಿಗಳನ್ನು ಸಮರ್ಪಿಸುವುದರ ಮೂಲಕ ಲಾಜಹೋಮ ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಿರ್ವಹಿಸುತ್ತಿರುವುದನ್ನು ತಾವು ಗಮನಿಸುತ್ತಿದ್ದೀರಿ. ಅಸರ್ಜತ ತತ್ ಪೃಶ್ನೀನಾ ಪೃಶ್ನಿತ್ವಮಿತಿ ಪೃಶ್ನೀತ್ವಂ ಯತ್ ಪೃಶ್ನಯಃ ಗೃಹ್ಯಂತೆ ಪೃಶ್ನೀನ್ ಏವ ತೈಃ ಕಾಮಾನ್ ಯಜಮಾನಃ ಅವೇತಿ ರುಂಧೆ ವಾಯುಃ ಅಸಿ ಪ್ರಾಣ ಇತಿ ಪ್ರಾಣಃ. ಓಂ ಯೋ ದೀಕ್ಷಾಮತಿರೇಚಯತಿ ಸಪ್ತಾಹಂ ಪ್ರಚರಂತಿ ಸಪ್ತವೈಶೀರ್ಷಣ್ಯಾಃ ಪ್ರಾಣಾಃ ಪ್ರಾಣಾದೀಕ್ಷಾ ಪ್ರಾಣೈರೇವ ಪ್ರಾಣಾನ್ ದೀಕ್ಷಾಮವರುಂಧೆ ಪೂರ್ಣಾಹುತಿಮುಕ್ತಮಾಂಜುಹೋತಿ ಸರ್ಪಂ ವೈ ಪೂರ್ಣಾಹುತಿಃ ಸರ್ಪಮೇವಾಪ್ನೋತಿ ಅಥೋ ಇಯಂ ವೈ ಪೂರ್ಣಾಹುತಿಃ ಅಸ್ಯಾಮೇವ ಪ್ರತಿಷ್ಠತಿ. ಓಂ ನಾರಾಯಣಾಯ ವಿದ್ಮಹೇ ವಾಸುದೇವಾಯ ಧೀಮಹಿ ತನ್ನೋ ವಿಷ್ಣುಃ ಪ್ರಚೋದಯಾತ್ ಸ್ವಾಹಾ. ಓಂ ಮಹಾದೇವ್ಯೈ ಚ ವಿದ್ಮಹೇ ವಿಷ್ಣುಪತ್ನ್ಯೈ ಚ ಧೀಮಹಿ ತನ್ನೋ ಲಕ್ಷ್ಮೀಃ ಪ್ರಚೋದಯಾತ್ ಸ್ವಾಹಾ. యౌవనమురాయలకు పెట్టని కోట అతివ యౌవనమురాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప అతివ యౌవనమురాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప కాంతకను చూపు మేఘంబులో పలి మెరుగు కాంతుని మనంబు చీకటి పాపను కాంతకను చూపు మేఘంబులో పలి మెరుగు కాంతుని మనంబు చీకటి పాపను ఇంటి చక్కని వదన మిందు బింబము విభుని వంటకను దోయి కలువల చొక్క చేయ ఇంటి చక్కని వదన మిందు బింబము విభుని వంటకను దోయి కలువల చొక్క చేయ అతివ యౌవనమురాయలకు పెట్టని కోట